हरिः ॐ ब्रह्मजिज्ञानं प्रथमं पुरस्ताद्विषीमतः सुरुचो वेन आवह सरुद्ध्या उपमा अस्य विष्टाश्वतस्त्वयोनिमसतश्च विवह पिता विराजा वृषभो रयीणाम् अन्तरिक्षं विश्वरूप आविवेश तमर्कैरभ्यर्चन्ति वत्सं ब्रह्मसन्तं ब्रह्मणा वर्धयन्तः ब्रह्मदेवानजनयत् ब्रह्म विश्वमिदं जगत् ब्रह्मणः क्षत्रं निर्मितं ब्रह्म ब्राह्मण आत्मना अन्तरस्मिन्निमे लोकाः अन्तर्विश्वमिदं जगत् ब्रह्मैव भूतानां ज्येष्ठं तेन कोऽर्हति स्पर्धितुं ब्रह्मन् देवास्त्रयस्त्रिपुंशत् ब्रह्मण्येन्द्र प्रजापति ब्रह्मन् हविश्वा भूतानि नावीवान्तः समाहिता चतस्राशाः प्रचरन्त्वग्नयः इमन्नो यज्ञन्नयतु प्रजानन् घृतं पिन्वन्नजरं सुवीरं ब्रह्म समिद्भवत्याहुतीनां वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् हरिः ॐ।